वाल्मीकीय रामायणं वालकांडं अथ चत्वारिंशः सर्गः। देवतानां वचः श्रुत्वा भगवान् वै पितामहः प्रत्युवाच सुसंस्त्रस्त्रान् कृतान्तवलमोहितान् यस्येयं वसुधा कृत्स्ना वासुदेवस्य धीमतः महिषी माधवस्येषा स एव भगवान् प्रभुः कापिलं रूपमास्थाय धारयत्यनिसंधरां तस्य कोपाग्निना दग्धा भविष्यन्ति नृपात्मजा। पृथिव्यश्चापि निर्भेदो दृष्ट एव सनातनः सगरस्य च पुत्राणां विनाशो दीर्घदर्शिनां पिता महावचः श्रुत्वा त्रयंस्तिंसदरिन्दमः देवः परमसंहृष्टः पुनर्जग्मुर्यथागतां सगरस्य च पुत्राणां प्रादुरासीन्महाश्वनः पृथिव्यां विद्यमानायां निर्घातसमनीश्वनः ततोः भित्वा महीशर्वां कृत्वा चापि प्रदक्षिणं सहितः सागरः सर्वे पितरं वाक्यमब्रुवन् परिक्रांता महीशर्वा सत्ववन्तश्च सूदितः देवदानवरक्षांसि पिशाचोरगपन्नगः न च पश्या महेश्वं ते अश्वहर्तारमेव च किं करिष्याम भद्रं ते बुद्धिरत्र विचार्यतां। तेषां तद्वचनं श्रुत्वा पुत्राणां राजसत्तमः सम्यन्यूरब्रवीद्वाक्यं सगरो रघुनन्दन भूयः खनत भद्रम्बो बिभेद्य वसुधातलम् अश्वहर्तारमासाद्य कृतार्थाश्च निवर्तत पितुर्वचनमासाद्य सगरस्य महात्मनः षष्टिः पुत्रसहस्राणि रसातलमभिद्रवन् खण्यमाने ततस्तस्मिन् दोदृशुः पर्वतोपमं दिशा गजं विरूपाक्षं धारयन्तं महीतलं सपर्वतवणां कृत्स्नां पृथिवीं रघुनन्दन धारयामास शिरसा विरूपाक्षो महागजः यदा पर्वणि काकुत्स्थ विश्रमार्थं महागजः खेदाचालयते शीर्षं भूमिकम्पस्तदा भवेत् तेतं प्रदक्षिणं कृत्वा दिशापालं महागजं मानयन्तो हिते राम जग्मुर्भित्वा रसातलं ततः पूर्वां दिशां भृत्वा दक्षिणां विविदुः पुनः दक्षिणस्यामपि दिशि ददृशस्ते महागजं महापद्मं महात्मानं सुमहत्पर्वतोपमं शिरसाधारयन्तं गां विस्मयं जग्मुरुत्तमं तेतं प्रदक्षिणं कृत्वा सगरस्य महात्मनः षष्टिः पुत्रसहस्राणि पश्चिमां विभिदुर्दिशं पश्चिमायामपि दिशि महान्तमचलोपमं दिशा गजं सोमनसं ददृशस्ते महाबलः तेतं प्रदक्षिणं कृत्वा पृष्ट्वा चापि निरामयं खनन्तः समुपाक्रान्ता दिशं सोमवतीं तदा उत्तरस्यां रघुश्रेष्ठ ददृशूर्हिमपाण्डुरं भद्रं भद्रेण वपुषा धारयन्तं महीमिमां समालभ्य ततः सर्वे कृत्वा चैनं प्रदक्षिणं षष्टिः पुत्रसहस्राणि बिभिर्दुर्वसुधातलं ततः प्रागुत्तरां गत्वा सागरः प्रथितां दिशं रोषादभ्य खनत् सर्वे पृथिवीं सगरात्मजः ते तु सर्वे महात्मानो भीमवेगा महाबलः ददृशुः कपिलं तत्र वासुदेवं सनातनं हयं च तस्य देवस्य चरन्तमभिदूरतः प्रहर्षमतुलं प्राप्तः सर्वे ते रघुनन्दन तेतं यज्ञहनं ज्ञात्वा क्रोधपर्याकुलेक्षणः खनित्रलाङ्गलभरा नानावृक्षशिलाधरः अभ्यधावन्तसंक्रुद्धास्तिष्ठतिष्ठेति चाब्रुवन् अस्माकं त्वं हि तुरगं यज्ञियं हतवानसि दुर्मेधस्त्वं हि सम्प्राप्तान् विद्धि नः सगरात्मजान् श्रुत्वा तद्वचनं तेषां कपिलो रघुनन्दन रोषेण महताविष्टो हुङ्कारमकरोत्तदा ततस्तेना प्रमेयेण कपिलेन महात्मना भस्मरासे कृतः सर्वे काकुत्स्थ सगरात्मजा। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये वालकाण्डे चत्वारिंशः सर्गः।